अजीब अधिकार। पुष्कल दृशा प्रत्याय पार्षदा संसार निबद्ध बंधन विधि ध्वंसाद् विशुद्धं स्फुट आत्माराम मनंत धाम महसा दक्षिण नित्योदितम् धीरोदात्मनाकुलं विलसति ज्ञानं मनोल्लादय। कार्यकोलाहलेन स्वयमपि निभृतः सन् पश्य षण्मासमेकम् हृदय सरसि पुंसः उद्गलाद्भिन्न धाम्नो ननु किमनुपलब्धिर्भाति किं चोपलब्धिः। सकलमपि विहाय नाय चिच्छक्तिरिक्तम् स्फुटतरमवगाह्य स्वं च चिच्छक्तिमात्रम् इममुपरिचरन्तं चारु विश्वस्य साक्षात् कलयतु परमात्मा मानमात्मन्यनन्तम्। चिच्छक्ति व्याप्त सर्वस्व सारो जीवयानयम् अतोतिरिक्ताः सर्वेऽपि भावाः पौद्गलिका मे। रागमोहादयो वा भिन्ना भावा सर्वैवास्य पुंसः तेनैवान्तस्तत्त्वतः पश्यतो मे नो द्रष्टाः स्युर्द्रष्टमेकं परं स्यात्। निर्वर्त्यते एन यदत्र किञ्चित् तदेव तत्स्यान्न कथञ्चनान्यत् रुक्मेण निर्वृत्तमिहासि कोशं
पश्यन्ति रूक्मं न कथञ्चनासिम्। सामग्र्यमिदं विदन्तु निर्माणमेकस्य हि पुद्गलस्य ततोऽस्त्विदं पुद्गल एव नात्मा यतः स विज्ञानघनस्ततोऽन्यः। घृतकुम्भाभिधानेऽपि कुम्भो घृतमयो न चेत् जीवो वर्णादिमज्जीवो जल्पनेऽपि न तन्मयः। अनाद्यनन्तमचलं स्वसंवेद्यमबाधितं जीवः स्वयं तु चैतन्यम् उच्चैश्चक्षकायते। आद्यै सहितस्तथा विरहितो द्वेधास्त्यजीवो यतो नामूर्तत्वमुपास्य पश्यति जगत् जीवस्य तत्त्वं ततः। इत्यालोच्य विवेचकैस्समुचितं नाव्याप्यति व्यापिवा व्यक्तं व्यञ्जितजीवतत्त्वमचलं चैतन्यमालम्बिता। जीवादजीवमिति लक्षणतो विभिन्नम् ज्ञानी जनोऽनुभवति स्वयमुल्लसन्तम्। अज्ञानिनो निरवधि प्रविजृम्भितोऽयम् मोहस्तु तत्कथमहो बतनानटीति। अस्मिन्ननादिनिमहत्यविवेकनाट्ये वर्णादिमान् नटति पुद्गल एव नान्यः। रागादिपुद्गलविकारविरुद्धशुद्ध चैतन्यधातुमय मूर्तिरयं च
जीवः। इत्थं ज्ञान क्रकचकलनापाटनं नाटयित्वा जीवा जीवो स्फुट विघटनं नैव यावत् प्रयातः विश्वं व्याप्य प्रसभ विकसत् व्यक्तचिन्मात्रशक्त्या ज्ञात्रद्रव्यं स्वयमतिरसात्तावदुच्चैश्चकाशे।